अभिवादये अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। निष्पक्षपारदर्शी परीक्षाभ्यः प्रशासनस्य बृहन्निर्णयः। केन्द्रीयान्वेषणाभिकरणं कुर्यात् नीट यूजी इति प्रतियोगितापरीक्षायां जातायाः कथितवञ्चनायाः निरीक्षणम्। नीट यूजी इत्यत्र अनुग्रहाङ्कप्राप्तानां परीक्षार्थिनां पुनः परीक्षाद्य। तत्रैव अद्य संकल्पिता नीट पीजी इति परीक्षा स्थगितीकृता। नूतनदिनाङ्कस्य शीघ्रमेव भवेत् उद्घोषणम्। प्रावृषः काले केन्द्रीयगृहमन्त्रिणः अमितशाहस्य अध्यक्षतायाम् अद्य भवेत् नवदिल्ल्याम् उच्चस्तरीयम् उपवेशनम्। देशे जलप्लवप्रबन्धनाय सज्जतानां भवेत् समीक्षा। दिल्ल्यां प्रवर्तमाने जलसङ्कटे राजनीतिकवाचावचिः प्रवर्तमानः। आम आदमी पार्टी इति दलस्य नेतॄणां प्रतिनिधिमण्डलमेकम् अद्य उपराज्यपालं सम्मिले। वस्तुसेवाकरपरिषदा अप्रामाणिकव्ययपत्रकाणाम् अवरोधाय देशे बायोमेट्रिक इति प्रविधिप्रवर्तनाय निर्णयः कृतः। दुग्धस्य सर्वप्रकारकेषु उत्पादेषु समानं 12% वस्तुसेवाकरप्रवर्तनाय कृतः परामर्शः। ऐषमः ICC T20 विश्वचषकप्रतियोगितायाः उपान्त्यचक्रात् पदमेकं दूरं भारतीयं दलं। ह्यः बाङ्ग्लादेशं 50 धावनाङ्कैः पराजित्य अङ्कतालिकायां प्रथमस्थानम् अर्जितवत् भारतम्। सोमवासरे ऑस्ट्रेलिया दलेन सह भविष्यति स्पर्धा। भारत दक्षिणाफ्रीकादलयोः महिलावर्गयोः एकदिवसीयक्रीडाशृङ्खलायाः तृतीया अन्तिमा च स्पर्धा अद्य। प्रथमयोः क्रीडयोः शृङ्खलायाम् अग्रवर्ति भारतदलं विजयश्रेयै वर्धमानम्। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी गतदिने बाङ्ग्लादेशस्य प्रधानमन्त्रिपदासीनां शेख हसीना इत्येतां नवदिल्ल्यां मिलितवान्। हैदराबाद हाउस इत्यत्र सम्प्राप्तायाः शेख हसीना इत्यस्याः प्रधानमन्त्री भव्यं स्वागतं विहितवान्। नेत्रोः मिथः विविधेषु द्विपक्षीयविषयेषु चर्चा अभवत्। प्रधानमन्त्री नरेन्द्र मोदी अथ बाङ्ग्लादेश प्रधानमन्त्री शेख हसीना च भारत बाङ्ग्लादेशयोः प्रतिनिधिमण्डलस्तरीयवार्तायाः नेतृत्वम् अकुरुताम्। देशयोः मिथः महत्त्वपूर्णेषु द्विपक्षीयविषयेषु चर्चा अभवत्, येषु ऊर्जा, जलसंसाधन, व्यापार, रक्षा, सहयोग, विकास, सहभागितादिविषयाः प्रमुखतां भजन्ते। तत्रैव भारत बाङ्ग्लादेशयोः प्रतिनिधिमण्डलस्तरीयवार्तायाः अनन्तरं देशयोः मिथः सहमतिपत्राणां किञ्च दृष्टिपत्राणाम् आदानप्रदानम् अभवत्। देशाभ्याम् आङ्किकीयसहभागितायै, हरितसहभागितायै च दृष्टिपत्राणि परस्परं विनिमयीकृतानि। सहैव समुद्रसहयोगपराणि, नीलार्थव्यवस्थासम्बद्धिसहमतिपत्राणि अपि विनिमयीकृतानि। स्वास्थ्यौषधिक्षेत्रे, आपत्प्रबन्धने, मत्स्यपालनक्षेत्रे सहमतिपत्राणाम् अद्यतनकरणेन सह सैन्यशिक्षाक्षेत्रे सहयोगसम्बन्धिपत्राणि अपि देशाभ्यां विनिमयीकृतानि। अन्तरिक्षक्षेत्रे सहयोगार्थं रेलसम्पर्कजालं स्रष्टुम् अथ समुद्रविज्ञाने सहयोगार्थम् अपि उभावपि देशौ सहमतिपत्राणाम् आदानप्रदानं कृतवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी अथ बाङ्ग्लादेश प्रधानमन्त्री शेख हसीना च द्विपक्षीयवार्तायाः अनन्तरं वक्तव्यं प्रकाशितवन्तौ। प्रधानमन्त्री नरेन्द्र मोदी तत्र भारतविकासे सर्वतः बृहत्तमसहभागिरूपेण बाङ्ग्लादेशं प्रतिपादितवान्। सः उक्तवान् यत् विविधक्षेत्रेषु जातया सहमत्या उभयोः देशयोः युवानः अवश्यं लाभान्विताः भवेयुः इति। 54 साझा नदियां भारत और बांग्लादेश को जोड़ती हैं। फ्लड मैनेजमेंट, अर्ली वार्निंग, ड्रिंकिंग वाटर प्रोजेक्ट्स पर हम सहयोग करते आए हैं। हमने 1996 के गंगा रिवर ट्रीटी के रिन्यूअल के लिए टेक्निकल स्तर पर बातचीत शुरू करने का निर्णय लिया है। बांग्लादेश में तीस्ता नदी के संरक्षण एवं प्रबंधन पर बातचीत के लिए शीघ्र ही एक टेक्निकल टीम बांग्लादेश का दौरा करेगी। फ्रेंड्स,
रक्षा सहयोग को और मजबूत करने के लिए डिफेंस प्रोडक्शन से लेकर सैन्य बलों के आधुनिकीकरण पर हमारी विस्तार से चर्चा हुई। हमने काउंटर टेररिज्म, कट्टरवाद और बॉर्डर के शांतिपूर्ण प्रबंधन पर अपनी सहभागिता को मजबूत करने का निश्चय किया है। बांग्लादेश प्रधानमंत्री च शेख हसीना तत्र भारतेन सह बांग्लादेशस्य दृढसम्बन्धान् प्रशंसितवती। सा प्रधानमन्त्रिणं नरेन्द्रमोदिनं बांग्लादेशप्रवासाय आमन्त्रितवती। बांग्लादेशस्य प्रधानमन्त्रिपदासीना असौ उक्तवती यत् देशयोः मिथः सहमतिपराः निर्णयाः द्विपक्षीयसम्बन्धानां दृढतां विज्ञापयन्ति इति। नीट इति परीक्षाम् अवलम्ब्य प्रवर्तमाने विवादे राष्ट्रीय परीक्षा परिषदा नीट पीजी प्रवेश परीक्षा स्थगिता अस्ति। नीट पीजी परीक्षा जून मासस्य 23 दिनाङ्के सुनिश्चिता आसीत्, परम् एकदिवसपूर्वम् एव नीट पीजी प्रवेश परीक्षा स्थगितीकृता। राष्ट्रीय परीक्षा परिषत् पक्षतः शीघ्रमेव प्रवेश परीक्षायाः दिनाङ्कघोषणा करिष्यते। स्वास्थ्यमन्त्रालयेन राष्ट्रीय परीक्षा परिषदा आयोज्यमानायाः नीट पीजी प्रवेश परीक्षायाः सम्पूर्णप्रक्रियायाः सूक्ष्ममूल्यांकनं कर्तुं निर्णयः स्वीकृतः अस्ति। एतदर्थं परीक्षा स्थगयितुं निर्णयः कृतः अस्ति। छात्राणाम् असुविधाविषये खिन्नतां प्रकटयन् मन्त्रालयेन उक्तं यत् एषः निर्णयः छात्राणां हिताय परीक्षाप्रक्रियायाः पवित्रतां च स्थापनाय कृतः अस्ति इति। नेशनल टेस्टिंग एजेंसी एनटीए इत्यस्य महानिदेशकः सुबोधकुमारः पदात् अपसारितः। तस्य स्थाने सेवानिवृत्तः भारतीय प्रशासनिक सेवाधिकारी प्रदीपसिंहः खरोलाः एनटीए इत्यस्य महानिदेशकः भवेत्। प्रदीपसिंहः खरोलाः कर्णाटकवर्गस्य भारतीय प्रशासनिकाधिकारी अस्ति। केन्द्रीय गृहमन्त्री अमितशाहः अद्य देशे जलौघप्रबन्धनस्य सज्जतासमीक्षायै उच्चस्तरीयोपवेशनस्य अध्यक्षतां कुर्यात्। प्रतिवर्षं प्रावृषा नदीनां जलस्तरवर्धनेन बिहारस्य, असमस्य अथ पूर्वराज्यानां विशालक्षेत्राणि जलमग्नानि भवन्ति। उत्तराखण्ड, हिमाचलप्रदेशराज्ययोः अथ अन्येषु केषुचित् राज्येषु अपि प्रावृट्काले भूस्खलनस्य वर्षासम्बद्धसमस्याः च भवन्ति इति ज्ञातमेव। शिक्षा मंत्रालयेन उच्चस्तरीया समितिः एका निर्मिता अस्ति। एषा समितिः परीक्षासु पारदर्शितायाः सुनिश्चयनम् अथ परीक्षाणां सुचारुतया निष्पक्षतया सञ्चालनं च करिष्यति। समितिः एषा 7 सदस्यान्विता अस्ति। समितौ भारतीयान्तरिक्षानुसन्धानसङ्घटनस्य पूर्वप्रमुखः डॉक्टर के राधाकृष्णन्, अखिल भारतीयायुर्विज्ञानसंस्थायाः पूर्वनिदेशकः डॉक्टर रणदीपः गुलेरिया, हैदराबाद विश्वविद्यालयस्य कुलपतिः प्रोफेसर बीजे रावः, IIT मद्रास इत्यस्य आचार्यः के राममूर्तिः, पीपल स्ट्रांग इत्यस्य सह संस्थापकः पंकज बंसलः, IIT दिल्ल्याः आचार्यः प्रोफेसर आदित्य मित्तलः, शिक्षा मंत्रालयस्य संयुक्त सचिवः गोविंद जायसवालः च सम्मिलिताः सन्ति। वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या नवदिल्ल्याम् आगामि केन्द्रीय अर्थसङ्कल्पनापत्रं राज्यानां केन्द्रशासितप्रदेशानां च वित्तमन्त्रिभिः सह उपवेशनस्य अध्यक्षतां कृतवती। उपवेशने केन्द्रीयवित्तराज्यमन्त्री पंकज चौधरी अपि उपस्थितः आसीत्। उपवेशने पञ्चराज्यानां मुख्यमन्त्रिणः, पञ्चराज्यानां च मुख्यमन्त्रिणः अथ विभिन्नराज्यानां वित्तमन्त्रिणः अधिकारिणः भागं गृहीतवन्तः। जुलाई मासे संसदि पत्रमेतत् प्रस्तोष्यते। अर्थसङ्कल्पनापत्रे राज्येभ्यः आधारभूतसंरचनायै 3,01,00,000,000,000 प्रदानस्य प्रावधानं कृतमासीत्। सर्वैः राज्यैः एतत् प्रावधानं श्लाघितम् अथ परिष्काराय परामर्शाः अपि प्रदत्ताः। केन्द्रीय गृहमन्त्री अमितशाहः दिल्ल्याः इंदिरा गांधी अन्ताराष्ट्रिय विमानस्थानके FTI TTP इत्यस्य उद्घाटनं कृतवान्। अनेन विदेशं गन्तुकामेभ्यः यात्रिभ्यः यात्रा अधिका सुविधापूर्णा भविष्यति। गृहमन्त्री विदेशयात्रिभ्यः विशेषप्रपत्रस्य योजनाम् आरब्धवान्। एतस्य नाम द फास्ट ट्रैक इमिग्रेशन ट्रस्टेड ट्रैवलर प्रोग्राम FTI TTP इति अस्ति।
संस्कृत संभाषण शिक्षणाय प्रयासरतं संस्कृत भारती संघटनं नित्यं नूतनान् प्रकल्पान् आयोजयति। एतस्मिन् क्रमे संस्कृत भारत्या इंडोनेशिया देशस्य बाली द्वीपे 10 दिवसीयस्य आवासीयवर्गस्य आयोजनं क्रियते। संस्कृत भारत्याः कनाडा USA एकांशाभ्याम् अपि एतस्मिन् वर्गे शिक्षार्थिनः प्रशिक्षकाः च सम्मिलिताः सन्ति। वर्गविद्यार्थिनः तत्र अन्ताराष्ट्रिययोगदिवसम् आचरितवन्तः इति विशेषः। संस्कृतेन सम्भाषमाणाः इमे वर्गार्थिनः सूर्योदयकाले समुद्रतीरे प्रातस्मरणपुरस्सरं विविधानि आसनानि कृतवन्तः। अस्मिन् मासे 9 दिनाङ्कतः 30 दिनाङ्कपर्यन्तं 10 दिनात्मकवर्गः अस्ति। USA संस्कृतभारत्या सह समूहकार्यं वयं वर्गम् आयोजयामः। तन्निमित्तं यौवनः अमेरिकातः आगतवन्तः। इदानीम् अन्तर्राष्ट्रीययोगदिनम् अस्ति, अतः वयं सूर्योदयसमये अत्र समुद्रतटे बालीद्वीपे अमत् प्रदेशे वयं योगाभ्यासम् आचरितवन्तः। प्रिय वीक्षकाः, वार्तावल्याः च समीक्षकाः अत्र भवतः सर्वान् संस्कृतानुरागिजनान् सविनयं स्मारयामः यत् वार्तावल्याः नवाङ्कस्य पुनः प्रसारणं निर्धारिते काले एव अर्थात् अद्य प्रातः 7:30 भवेत्। सर्वेपि भवन्तः एतमङ्कम् अवलोकयन्तु, स्वप्रतिक्रियाः च लिखन्तु इति। तावत् एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।